లక్ష్మణకి మధ్య ఇష్టం ఉంటుంది తీసుకున్నాను కానీ అదే అనుకుంటా श्रीनिवास नामधेयस्य साईलक्ष्मी नाम्न्याः यजमानस्य सर्वेषां सह कुटुम्बानां च क्षेमस्थैर्य धैर्य वीर्य विनयाभयारोग्य जनकलगोत्रोत्तमस्य सुरेन्द्र नामधेयस्य सुप्रिया नाम्न्याः साई नामधेयस्य देवी नाम्न्याः नगरचितमहन्मणिमध्य वैढूर्य प्रमुख वरमणिखचितो भवतु राम राघव बलभद्र कृष्ण कल्कियादि दशमूर्त्याभयारोग्य ऐश्वर्याभिवृद्धिर्भूयानिरत्रभवन्तः श्रीविजयाभयारोग्य ऐश्वर्याभिवृद्धिर्भूयानिरत्रभवन्तः अयं दिव्यालयः स्वर्णशाला रत्नशाला रत्नशाला आश्रिशाला परिपूर्णाराधनं भूयानिरत्रभवन्तः श्रीमन्तो महान्तो गृह्णन्तो अस्मिन् दिव्यालये कथान्नित्यस्यास्य देवदेवस्य भगवतो नारायणस्य श्रीयः पुरुषोत्तमस्य त्रयं मनसा ददा अतो देवावन्तु नायतो विष्णुर्विचक्रमे इदं विष्णुर्विचक्रमे त्रेधामिदवे फलोभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि वस्य दयवो बलानि वस्पते इन्द्रस्य దండం పెట్టుకోవడం మానేసి అంత వీడియో తీస్తాడు దేవుడు ఎవరు పట్టు వస్తారు గాపిచ్చి రాజా परिपूर्णानुग्रह प्रसाद सिद्धिरस्तु सतेन्द्रियायुष्येन्द्रिये प्रतिष्ठति धनं पशुं बहुपत्रलाभं शतशं वत्सरं दीर्घमायुः